अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता लोकानामुपकाराय तस्मै पाणिनये नमः। नमो नमः। नमः सर्वेभ्यः। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अधुना अहं कर्तृकारकविषये किञ्चित् प्रस्तौमि। वयं जानीमः एस् पाठ्यक्रमे तत्र कारकं निर्दिष्टमस्ति, परन्तु प्रश्नपत्रे तथा कारकस्य भेदानां विषये प्रश्नः आगच्छति। पुनः तत्र कारकाणां भेदेषु किम् उदाहरणं वर्तते तद्विषये प्रश्नः आगच्छति। विविधेषु प्रौढग्रन्थेषु वर्तमानानां विषयाणाम् आधारेण एव प्रश्नाः भवन्ति, यथा वाक्यपदीयम् आधारेण, पुनः प्रौढमनोरमा, परिभाषेन्दुशेखर, महाभाष्यम् इत्यादीनां ग्रन्थानाम् आधारेण यदा प्रश्नाः भवन्ति तदानीं किञ्चित् काठिन्यम् अनुभूयते। तन्निवारणाय मदीयः प्रयासः वर्तते, कथं वयं सरलैः उपायैः एतेषां विषये किञ्चित् ज्ञानं प्राप्तुम् अर्हामः। चलतु आरभामहे। भवन्तः ससावधानं किञ्चित् पश्यन्तु। यदि इच्छन्ति तर्हि एतत् भवन्तः स्वपुस्तिकायां लिखन्तु अपि। वयं जानीमः तत्र कारकं किं भवति, पुनः कारकस्य प्रकाराः के सन्ति तद्विषये किञ्चित् उक्त्वा अग्रे चलामि। तत्र किं नाम कारकं यदि जिज्ञासा भवति, क्रियान्वयित्वं कारकत्वम् इति उच्यते। यदि क्रियया सह सम्बन्धः भवति तर्हि कारकं भवति। करोति क्रियां निवर्तयति इति कारकम् इति महाभाष्यकारेण पतञ्जलिना उक्तं। साक्षात् क्रियाजनकं कारकं वर्तते, क्रियायाः यत् जनकं भवति तदपि कारकं भवति। यदि क्रियया सह सम्बन्धः नास्ति तर्हि कारकं न भवति। यथा इदानीं चिन्तयतु, पुत्रः गच्छति। पुत्रः गच्छति इत्यत्र अस्मिन् वाक्ये गच्छति क्रिया, परन्तु कः गच्छति? पुत्रः गच्छति। तर्हि पुत्रः कर्ता। गमनक्रियया सह पुत्रस्य सम्बन्धः अस्ति, अतः अत्र कारकं भवति, कारकत्वं वर्तते। परन्तु यदि अहं वदामि रामस्य पुत्रः गच्छति, तर्हि रामः न गच्छति खलु। रामस्य सम्बन्धः नास्ति क्रियया सह, परन्तु रामस्य सम्बन्धः पुत्रेण सह अस्ति। जन्यजनकभावसम्बन्धः वर्तते। क्रियया सह सम्बन्धः नास्ति इति हेतोः रामस्य इति षष्ठीविभक्तौ अत्र कारकत्वं न दृश्यते, केवलं सम्बन्धविवक्षायां षष्ठी भवति। तत्र कारकं यदि व्युत्पत्तिं वयं पश्यामः, तत्र डुक्रीयकरणे इति क्रू धातुः इति उच्यते। तत्र णुवुल् प्रत्यययोगे यदा लकारस्य हलन्त्यं सूत्रेण इति संज्ञा, ण इत्यस्य चुटु इत्यनेन इति संज्ञा, तस्य लोपः, तदनन्तरम् उ इति शेषः भवति। तदनु युवर नाकौ इत्यनेन सूत्रेण अक आदेशः भवति। तदनन्तरं तत्र यतोहि अङ्गस्य अन्ते ऋकारः अस्ति, अचोयिणीति इति सूत्रेण तत्र वृद्धिः भवति। क्रू इत्यस्य कार इति भवति, कार प्लस अक कारक इति पदम्। नपुंसकलिङ्गं वर्तते कारकं। तत्र कारकाणां भेदः विषये यदा प्रश्नः आगच्छति, कति कारकाणि सन्ति, कारकं कतिविधम् इति उच्यते, तत्र कारकं षड्विधं भवति। तद्यथा कर्ता कर्म च करणं सम्प्रदानं तथैव च अपादानाधिकरणम् इत्याहुः कारकाणि षड्। एतानि कारकाणि भवन्ति, षड् कारकाणि सन्ति। यथा कर्ता, कर्म, करणं, सम्प्रदानम्, अपादानम्, अधिकरणम्। एतत्तु सामान्यतया सर्वे जानन्ति एव। परन्तु यदा एतेषां कारकाणां पुनः भेदाः के सन्ति इति पृच्छ्यते, यथा कर्म कतिविधं, कर्ता कतिविधः, करणं कतिविधं, तादृशः प्रश्नः आगच्छति चेत् किञ्चित् काठिन्यम् अनुभूयते। चलतु आरभामहे। तत्र कर्ता कतिविधः इति ज्ञास्यामः। प्रथमं कारकं किं? कर्तृकारकं भवति। तत्र किं नाम कारकम् इति चेत् अत्र एका कारिका उच्यते। प्रवृत्तौ च निवृत्तौ च कारकाणां य ईश्वरः अप्रयुक्तः प्रयुक्तो वा कर्ता कारकमिष्यते। तत्र कर्तुः विषये इयं पङ्क्तिः विद्वद्भिः उक्ता वर्तते। प्रवृत्तौ पुनः निवृत्तौ कारकाणां यः ईश्वरः भवति सः भवति कर्ता। अप्रयुक्तः भवतु अथवा प्रयुक्तः भवतु, कर्तृकारकं भवति, प्रयुक्तः अपि अप्रयुक्तः अपि। तर्हि तत्र कारकाणां यदा भेदाः के इति प्रश्नः भवति, तत्र कर्तृकारकस्य के भेदाः सन्ति, कर्ता कतिविधः इति चेत्
तत्र उच्यते कर्ता त्रिविधः। कर्ता कतिविधः? कर्ता त्रिविधः। तर्हि तत्र प्रकाराः के? आदौ प्रथमः भवति शुद्धकर्ता, द्वितीयः भवति हेतुकर्ता, तृतीयः भवति कर्मकर्ता। तदनन्तरं शुद्धकर्ता। शुद्धकर्ता कः? कथं जानीमः? सामान्यं वाक्यम् अस्ति, रामः ग्रामं गच्छति। अस्मिन् वाक्ये पदत्रयमस्ति। क्रियापदं भवति गच्छति, कर्तृपदं वर्तते रामः। रामः गच्छति। कः गच्छति? रामः गच्छति। रामः कुत्र गच्छति इति प्रश्ने सति उत्तरमागच्छति ग्रामं। तर्हि ग्राम इति पदं कर्मपदमस्ति, परन्तु प्रश्नः अस्ति शुद्धकर्ता कः अत्र? तर्हि अत्र रामः यः शब्दः अस्ति, कर्तृत्वं यत्र वर्तते, एतत् पदं कर्तृपदं वर्तते। पुनः अत्र रामः शुद्धकर्ता भवति। तथैव सामान्यम् उदाहरणं भवन्तः लेखितुम् अर्हन्ति। यथा बालकः लिखति, छात्रः पुस्तकं पठति, अत्र छात्रः भवति शुद्धकर्ता। माता जलम् आनयति, माता भवति शुद्धकर्तृपदं। तर्हि एवं प्रकारेण सामान्यतया शुद्धकर्ता ज्ञायते। तदनन्तरं द्वितीयः भेदः अस्ति हेतुकर्ता। हेतुकर्ता कः भवति? हेतुकर्ता वर्तते तत्प्रयोजक हेतुश्च इति सूत्रेण कर्तृसंज्ञा एतस्य भवति। यथा इदानीम् एणिञ् प्रत्ययान्तपदम् अस्ति। पश्यतु, इतः पूर्वं यत् उदाहरणम् अस्माभिः दृष्टं, गच्छति इति अत्र णिच् प्रत्ययः नास्ति, अणिच् वर्तते। न अणिच्, अणिच्। अणिजन्त पदस्य, क्रियापदस्य यः कर्ता भवति सः भवति शुद्धकर्ता। यथा पठति, लिखति, खादति, चलति, गच्छति, आगच्छति, एतेषां क्रियापदानां यः कर्ता भवति सः भवति शुद्धकर्ता। परन्तु यदा वयं णिच् प्रत्ययान्तं योजयामः, यथा गम धातोः प्रेरणार्थे, हेतु अर्थे यदि वयं णिच् योजयामः, णिच् द्विविधं भवति, स्वार्थे भवति, हेतौ अपि भवति। अत्र हेतु अर्थे, प्रेरणार्थे णिच् भवति, तदानीं गमयति इति रूपं सिद्ध्यति। अत्र उदाहरणमस्ति, देवदत्तः यज्ञदत्तं गमयति। तर्हि अत्र गमयति इति क्रियायाः यः कर्ता वर्तते, कः कर्ता अस्ति? देवदत्तः। देवदत्तः अत्र हेतुकर्ता अस्ति। अवगतं? तर्हि देवदत्तः कीदृशः? हेतुकर्ता भवति। पुनः अत्र नियमः कः चेत् अत्र क्रियापदं भवति णिजन्तं भवति। इदानीं चिन्तयतु, इतोपि एकम् उदाहरणं ददामि। पठति। कः पठति? छात्रः पठति। छात्रः कर्ता, अत्र छात्रः शुद्धकर्ता, परन्तु पठति इत्यत्र यदि वयं पठ धातोः णिच् योजयामः तदानीं णिच् प्रत्ययान्तपदं भवति, तत्र पाठयति, लट् लकारे। यदि पाठयति भवति, अन्यः कर्ता आगच्छति, शिक्षकः छात्रं पाठयति। तर्हि अत्र पाठयति णिजन्तम् अस्ति। एतस्य यः कर्ता वर्तते शिक्षकः, एषः भवति हेतुकर्ता। अवगतं? प्रयोजककर्ता, हेतुकर्ता अथवा प्रयोजककर्ता, एतस्य अन्य नाम भवति प्रयोजककर्ता। यः प्रयोजयति, प्रेरयति, तर्हि हेतुकर्ता भवति प्रयोजक। तदनन्तरं तृतीयः भेदः अस्ति कर्मकर्ता। कर्मकर्ता कः? इदानीं णिञ्चन्तं यदा पदं भवति, णिच् प्रत्ययान्तं क्रियापदं भवति, तस्य यः कर्ता वर्तते देवदत्तः, सः भवति हेतुकर्ता। परन्तु यत् कर्मपदमस्ति, अत्र कर्म अस्ति, परन्तु इतः पूर्वं किम् आसीत्? कर्ता आसीत्। यज्ञदत्तः गच्छति। यज्ञदत्तः गच्छति। अत्र यज्ञदत्तः कर्ता आसीत्, परन्तु गच्छति इत्यत्र यदा गमयति भवति, तदानीं गमयति इत्यत्र णिजन्ते सति देवदत्तः कर्ता भवति, यज्ञदत्तः कर्म भवति। अतः यज्ञदत्तः कर्मकर्ता इति उच्यते।
देवदत्तः यज्ञदत्तं गमयति इत्यत्र कर्मकर्ता भवति यज्ञदत्त। तथैव शिक्षकः छात्रं पाठयति इत्यत्र छात्रः भवति कर्मकर्ता। यतोहि अत्र कर्मत्वेन अस्ति, परन्तु यद्यपि कर्मपदमस्ति पूर्वं तस्मिन् कर्तृत्वम् आसीत्, तदर्थम् एषः कर्मकर्ता अस्ति। पच्यते ओदनः स्वयम् एव, एवमपि उदाहरणं तत्र प्राप्तुं शक्यते। पच्यते ओदनं स्वयम् एव, दह्यते काष्ठं स्वयम् एव, तादृशमपि उदाहरणं भवति कर्मकर्तुः उदाहरणं। तर्हि सामान्यतया तत्र कर्ता त्रिविधः इति अस्माभिः ज्ञातं। एणिच् प्रत्ययान्त यदा भवति, एणिच् प्रत्ययान्त क्रियापदं भवति, तत्र कर्ता हेतुकर्ता भवति। एणिच् प्रत्ययान्त प्रयोगे गमयति इत्यस्य प्रयोगे यदा वयं कर्मपदं पश्यामः यज्ञदत्तः भवति कर्मकर्ता। पुनः एतादृशमपि उदाहरणं भवति चेत् पच्यते ओदनः स्वयमेव, अत्र पच्यते ओदनः अत्र कीदृशं वर्तते, न कर्मकर्ता, ओदनः इति अत्र कर्मकर्ता वर्तते। तर्हि एवमपि अस्माभिः उदाहरणं द्रष्टुं शक्यते। शुद्धकर्तुः उदाहरणं सामान्यमस्ति। बालकः गृहं गच्छति, रामः पुस्तकं पठति। एतेषु उदाहरणेषु कर्तृपदं यदस्ति तत्पदं वर्तते शुद्धकर्तुः उदाहरणम्। एवं प्रकारेण तत्र कर्मकर्तुः, पुनः शुद्धकर्तुः, पुनः हेतुकर्तुः उदाहरणानि प्रदत्तानि। अहं चिन्तयामि स्पष्टता स्यात्। यदि स्पष्टता नास्ति भवन्तः प्रश्नं प्रष्टुम् अर्हन्ति। भवन्तः प्रत्येकमपि कर्तुः एकमेकम् उदाहरणं लिखित्वा प्रेषयन्तु कमेण्ट् बाक्स् मध्ये। यदि लेखितुं शक्नुवन्ति तर्हि अहं जानामि भवताम् अवगमनम् अभवत् इति। अस्तु, अग्रे वयं कर्मणः भेदः विषये अग्रिमायां कक्षायाम् आलोचयामः। भवन्तः एतत् किञ्चित् अन्येभ्यः परीक्षार्थिभ्यः प्रेषयन्तु, येन सर्वे लाभान्विताः भविष्यन्ति। भवतां सफलतायै मदीयः प्रयासः अस्ति। समयाभावात् तत्र पाठ्यांशं स्वीकर्तुं न शक्नोमि, तथापि यदा कदापि समयः प्राप्यते मध्ये मध्ये भवतां सहयोगाय प्रयते। भवतां सर्वेषां कृते शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।